श्रीमद् वाल्मीकि रामायणम् अयोध्याकाण्डम् 11 सर्गः। तं मन्मथशरैः विद्धं कामवेगवशानुगम् उवाच पृथिवीपालं कैकेयी दारुणं वचः। नास्मि विप्रकृता देव केनचित् न अवमानिता। अभिप्रायस्तु मे कश्चित् तम् इच्छामि त्वया कृतं। प्रतिज्ञां प्रतिजानीष्व यदि त्वं कर्तुमिच्छसि। अथ ते व्याहरिष्यामि यथा अभिप्रार्थितं मया। तामुवाच महाराजः कैकेयीम् ईषत् उत्स्मयः। कामी हस्तेन संगृह्य मूर्धजेषु भुवि स्थितम्। अवलिप्तेन जानासि त्वत्तः प्रियतरो मम। मनुजः मनुजव्याघ्रात् रामाद अन्यो न विद्यते। तेन अजय्येन मुख्येन राघवेण महात्मना शेपेते जीवनार्हेण। ब्रूहि यन्मनसा ईप्सितं यं मुहूर्तम् अपश्यन्स्तो न जीवेतमहं ध्रुवं। तेन रामेण कैकेयी शपेते वचनक्रियाम्। आत्मना च आत्मजैश्च अन्यैः वृणे यं मनुजर्षभं। तेन रामेण कैकेयी शपेते वचनक्रियं। भद्रे हृदयमपि एतद् अनुमृश्य उद्धरस्व मे। एतत् समीक्ष्य कैकेयी ब्रूहि यत् साधु मन्यसे। बलम् आत्मनि पश्यन्ति न विशङ्कितुमर्हसि। करिष्यामि तव प्रीतिं सुकृतेन अपि ते शपे। सा तदर्थमनां देवी तम् अभिप्रायम् आगतं। निर्माद्यस्थाच्च हर्षाच्च बभाषे दुर्वचं वचः। तेन वाक्येन संहृष्टा तम् अभिप्रायमात्मनः व्याजहार महाघोरम् अभ्यागतम् इव अन्तकम्। यथाक्रमेण शपसे वरं मम ददासि च तच्छृण्वन्तु त्रयस्त्रिंशद् देवाः स इन्द्रपुरोगमाः। चन्द्र आदित्यौ नभश्चैव ग्रहा रात्रि अहनि दिशः। जगच्च पृथिवी च इयं स गन्धर्वाः स राक्षसाः। निशाचराणि भूतानि गृहेषु गृहदेवताः। यानि च अन्यानि भूतानि जानीयुः भाषितं तव। सत्यसन्धो महातेजाः धर्मज्ञः सत्यवाक्शुचिः। वरं मम ददाति एष सर्वे शृण्वन्तु दैवताः। इति देवी महेश्वासं परिगृह्य अभिवशस्य च। ततः परम् उवाच इदं वरदं काममोहितं। स्मर राजन् पुरावृत्तं तस्मिन् देवासुरे रणे। तत्र त्वां चावयत् शत्रुः तव जीवितम् अन्तरा। तत्र चापि मया देव यत्त्वं सम् अभिरक्षितः। जाग्रत्या यतमानायाः ततो मे प्रददौ वरौ। तौ दत्तौ च वरौ देव निक्षेपौ मृगयामि अहम्। तव एव पृथ्वीपाल सकाशे रघुनन्दन। तत्प्रतिश्रुत्य धर्मेण न चेत् दास्यामि मे वरम्। अद्य एव हि प्रहास्यामि जीवितं त्वद्विमानिता। वाङ्मात्रेण तथा राजा कैकेय्या स्ववशे कृतः। प्रचस्कन्द विनाशाय पाशं मृगयव आत्मनः। ततः परम् उवाच इदं वरदं काममोहितं। वरौ देयौ त्वया देव तदा दत्तौ महीपते। तौ तावद् अहम् अद्य एव वक्ष्यामि शृणु मे वचः। अभिषेकसमारम्भः राघवस्य उपकल्पितः। अनेन एव अभिषेकेण भरतः मे अभिषिच्यताम्। यः द्वितीयः वरः देव दत्तः प्रीतेन मे त्वया। तदा देवासुरे युद्धे तस्य कालो अयमागतः। 95 वर्षाणि दण्डकारण्यमाशितः। क्षीर अजिनधरः धीरः रामः भवतु तापसः। भरतः भजतामद्य यौवराज्यम् अकण्टकम्। एष मे परमः कामः दत्तमेव वरं वृणे। अद्य चैव हि पश्येयं प्रयान्तं राघवं वने। स राजराजः भव सत्यसङ्गरः। कुलं च शीलं च हि जन्मरक्ष च। परत्रवासे हि वदन्ति अनुत्तमं। तपोधनाः सत्यवचः हितं नृणाम्। इत्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 11 सर्गः। सीतारामाभ्यां नमः।
द्वादश सर्गः। ततः श्रुत्वा महाराजः कैकेय्या दारुणं वचः चिन्तामपि समापेदे मुहूर्तं प्रतताप च। किं नु मे अयं दिवा स्वप्नः चित्तमोहो अपि वा मम अनुभूतः उपसर्गः वा मनसः वापि उपद्रवः इति सञ्चिन्त्य तद्राजा न अद्य गच्छत् तदा सुखं प्रतिलभ्य ततः संज्ञां कैकेयी वाक्यथापितः व्यतितः विक्लवश्चैव व्याघ्रीं दृष्ट्वा यथा मृगः असंवृत्तायाम् आसीनः जगत्यां दीर्घमुच्छ्वसन् मण्डले पन्नगः रुद्धः मन्त्रैः इव महाविशः अहो दिग् इति स अमर्षः वाचम् उक्त्वा नराधिपः मोहम् आपेदिवान् भूयः शोक उपहतचेतनः चिरेण तु नृपः संज्ञां प्रतिलभ्य दुःसुदुःखितः कैकेयीम् अब्रवीत् क्रुद्धः निर्दहन्निव तेजसा नृशंसे दुष्टचारित्रे कुलस्य अस्य विनाशिनी किं कृतं तव रामेण पापे पापं मयापि वा सदा ते जननी तुल्या मृत्युं भगति राघवः तस्य एवं त्वम् अनर्थाय किन्निमित्तम् इह उद्यता त्वं मया आत्मविनाशाय भवनं स्वं निवेशिता अविज्ञानात् उपसुता नृपसुता व्याळा तीक्ष्णविषा यथा जीवलोकः यदा सर्वाः रामस्य आह गुणस्थवम् अपराधं कम् उद्दिश्य त्यच्छामि इष्टम् अहं सुतं कौसल्यां च सुमित्रां च त्यजेयम् अपि वा श्रियं जीवितं च आत्मनः रामं न तु एव पितृवत्सलं परा भवति मे प्रीतिः दृष्ट्वा तनयम् अग्रजम् अपश्यतः तु मे रामं नष्टं भवति चेतनं तिष्ठेद् लोकः विना सूर्यं सस्यं वा सलिलं विना न तु रामं विना देहे तिष्ठेतु मम जीवितं तद् अलं त्यज्यताम् एष निश्चयः पापनिश्चये अपि ते चरणौ मूर्ध्ना स्पृशामि एष प्रसीद मे किमर्थं चिन्तितं पापे त्वया परमदारुणम् अथ जिज्ञाससे मां त्वं भरतस्य प्रिय अप्रिये अस्तु यत् तत् त्वया पूर्वं व्याहृतं राघवं प्रति समे ज्येष्ठसुतः श्रीमान् धर्मज्येष्ठ इतीव मे तत्त्वया प्रियवादिन्या सेवार्थं कथितं भवेत् तच्छ्रुत्वा शोकसन्तप्ता सन्तापयसि मां वृषम् आविष्टासि गृहे शून्ये सा त्वं परवशं गता इक्ष्वाकूणां कुले देवी सम्प्राप्तः सुमहान् अयम् अनयः नयसम्पन्ने यत्र ते विकृतामतिः न हि किञ्चित् अयुक्तं वा विप्रियं वा पुरा मम अकरोः त्वं विशालाक्षी तेन न श्रद्ददामि ते ननु ते राघवः तुल्यः भरतेन महात्मना बहुशः हि स्म बाले त्वं कथाः कथयसे मम तस्य धर्मात्मनः देवी वने वासं यशस्विनः कथं रोचयसे भीरु नववर्षाणि पञ्च च अत्यन्तसुकुमारस्य तस्य धर्मे कृत आत्मनः कथं रोचयसे वासम् अरण्ये वृषदारुणे रोचयसि अभिरामस्य रामस्य शुभलोचने तव शुश्रूषमाणस्य किमर्थं विप्रवासनं रामो हि भरतात् भूयः तव शुश्रूषते सदा विशेषं त्वयि तस्मात् तु भरतस्य न लक्षये शुश्रूषां गौरवं चैव प्रमाणं वचनक्रियां कः तु भूयस्तरं कुर्याद् अन्यत्र पुरुषर्षभात् बहूनां स्त्रीसहस्राणां बहूनां च उपजीविनां परिवादः अपवादः वा राघवेन उपपद्यते सान्त्वयन् सर्वभूतानि रामः शुद्धेन चेतसा गृह्णाति मनुजव्याघ्रः प्रियैः विषयवासिनः सत्येन लोकान् जयति द्विजान् दानेन राघवः गुरून् शुश्रूषया वीरः धनुषा युधिशास्त्रवान् सत्यं दानं तपस्त्यागः मित्रता शौचमार्जवं विद्या च गुरुशुश्रूषा ध्रुवाणि एतानि राघवे तस्मिन् आर्जवसम्पन्ने देवी देव उपमे कथं पापम् आशंससे रामे महर्षिसमतेजसी न स्मरामि अप्रियं वाक्यं लोकस्य प्रियवादिनः स कथं त्वत्कृते रामं वक्ष्यामि प्रियमप्रियं क्षमा यस्मिन् तपस्त्यागः सत्यं धर्मकृतज्ञता अपि अहिंसा च भूतानां तमृते का गतिर्मम मम वृद्धस्य कैकेयी गत अन्तस्य तपस्विनः दीनं लालप्यमानस्य कारुण्यं
कर्तुमर्हसि पृथिव्यां सागर अन्तायां यत्किञ्चित् अधिगम्यते तत्सर्वं तव दास्यामि मा च त्वं मन्युम् आविश अञ्जलिं कुर्मि कैकेयी पादौ चापि स्पृशामि ते शरणं भव रामस्य मा अधर्मः माम् इह स्पृशेत् इति दुःख अभिसन्तप्तं विलपन्तम् अचेतनं गूर्णमानं महाराजं शोकेन समविप्लुतं पारं शोकार्णवस्य आशु प्रार्थयन्तं पुनः पुनः प्रत्युवाच अथ कैकेयी रौद्रतरं वचः यदि दत्त्वा वरौ राजन् पुनः प्रत्यनुतप्यसे धार्मिकत्वं कथं वीर पृथिव्यां कथयिष्यसि यदा समेता बहवः त्वया राजश्रयः सह कथयिष्यन्ति धर्मज्ञ तत्र तं किं प्रति वक्ष्यसि यस्याः प्रसादे जीवामि या च माम् अभ्यपालयत् तस्याः कृता मया मिथ्या कैकेय्या इति वक्ष्यसि किल्बिषं त्वं नरेन्द्राणां करिष्यसि नराधिप यो दत्त्वा वरमद्य एव पुनः अन्यानि भाषसे शैब्यः श्येन कपोतीये स्वमांसं पक्षिणे ददौ अलर्कः चक्षुषी दत्त्वा जगाम गतिम् उत्तमां सागरः समयं कृत्वा न वेळामतिवर्तते समयं मा अनृतं काशीः पूर्ववृत्तम् अनुस्मरन् सत्वं धर्मं परित्यज्य रामं राज्ये अभिषिच्य च सह कौसल्यया नित्यं स्मरन्तुम् इच्छसि दुर्मते भवतु अधर्मः धर्मः वा सत्यं वा यदि वा अनृतं यत्त्वया संश्रुतं मह्यं तस्य नास्ति व्यतिक्रमः अहं हि विषम् अद्यैव पीत्वा बहु तव अग्रतः पश्यतः ते मरिष्यामि रामः यदि अभिषिच्यते एक अहम् अपि पश्येयं यदि अहं राममातरम् अञ्जलिं प्रति गृह्णन्तीं श्रेयः ननुमतिर्मम भरतेन आत्मना च अहं शपेते मनुजाधिप यदा न अन्येन तुष्येयं ऋते रामविवासनात् एतावदुक्त्वा वचनं कैकेयी विररामः विलपन्तं च राजानं न प्रतिव्याजहार सा श्रुत्वा तु राजा कैकेय्या वाक्यं परम् अशोभनं रामस्य च वने वासं ये ऐश्वर्यं भरतस्य च न अभ्यभाषत कैकेयीं मुहूर्तं व्याकुल इन्द्रियः प्रैच्छत अनिमिषः देवीं प्रियाम् अप्रियवादिनीं तां हि वज्रसमां वाचामाकर्ण्य हृदय अप्रियां दुःखशोकमयीं श्रुत्वा राजा न सुखितः अभवत् स देव्या व्यवसायं च घोरं च शपथं कृतं ध्यात्वा राम इति निःश्वस्य छिन्नतरुः इव अपतत् नष्टचित्तः यथा उन्मत्तः विपरीतः यथा आतुरः कृततेजा यथा सर्पः बभूव जगतीपतिः दीनया आतुरया वाचा इति होवाच कैकेयी अनर्थम् इमम् अर्थावं खेन त्वम् उपदेशिता भूत उपगतचित्तेव ब्रुवन्ति मां न लज्जसे शीलव्यसनम् एतत्ते न अभिजानामि अहं पुरा बालायाः तत्तु इदानीं ते लक्ष्ये विपरीतवत् कुतो वा ते भयं जातं ज्ञात्वम् एवं विदम्बरं राष्ट्रे भरतमासीनं वृणीषे राघवं वने विरम एतेन भावेन त्वम् एतेन अनृतेन च यदि भर्तुः प्रियं कार्यं लोकस्य भरतस्य च नृशंसे पापसङ्कल्पे क्षुद्रे दुष्कृतकारिणि किं नो दुःखम् अलीकं वा मयि रामे च पश्यसि न कथञ्चित् ऋते रामात् भरतः राज्यमावसेत् रामात् अभिहितं मन्ये धर्मतः बलवत्तरं कथं द्रक्ष्यामि रामस्य वनं गच्छ इति भाषिते मुखवर्णं विवर्णं तु यथैव इन्दुम् उपप्लुतं तां तु मे सुकृतां बुद्धिं सुहृद्भिः सह निश्चितां कथं द्रक्ष्यामि अपावृत्तां परैः इव हतां छमों किं मां वक्ष्यन्ति राजानः नानादिग्भ्यः समागताः बालः बद अयम् ऐक्ष्वाकः चिरं राज्यमकारयत् यदा हि बहवः वृद्धाः गुणवन्तः बहुश्रुताः परिपक्ष्यन्ति काकुत्स्थं वक्ष्यामि अहं कदा तथा कैकेय्या
क्लिश्यमानेन पुत्रः प्रव्राजितो मया यदि सत्यं ब्रवीमि एतत् तद् असत्यं भविष्यति किं मां वक्ष्यति कौसल्या राघवे वनमास्तिते किं च येनां प्रतिवक्ष्यामि कृत्वा विप्रियम् ईदृशं यदा यदा च कौसल्या दासीव च सखीव च भार्यावत् भगिनीवत् च मातृवत् च उपतिष्ठति सततं प्रियकामा मे प्रियपुत्रा प्रियं वदा न मया सत्कृता देवी सत्कार अर्हा कृते तव इदानीं तत्तपति मां यन्मया सुकृतं त्वयि अपत्यव्यञ्जन उपेतं भुक्तमन्नम् इव आतुरं विप्रकारं च रामस्य सम्प्रयाणं मनस्य च सुमित्रा प्रेक्ष्य वैभीता कथं मे विश्वसिष्यति कृपणं वद वैदेही शोष्यति द्वयम् अप्रियं मां च पञ्चत्वमापन्नं रामं च वनमाश्रितं वैदेही वद मे प्राणान् शोचन्ति शपयिष्यति हीना हिमवतः पार्श्वे किन्नरेण इव किन्नरी न हि रामम् अहं दृष्ट्वा प्रवसन्तं महावने चिरं जीवितुमाशंसे रुदन्तीं चापि मैथिली सा नूनं विधवा राज्यं सुपुत्रा कारयिष्यसि सतीं त्वाम् अहम् अत्यन्तं व्यवस्यामि असतीं सतीं रूपिणीं विषसंयुक्तां पीत्वा इव मदिरां नरः अनृतैः बदमां सान्त्वयन्ति स्म भाषसे गीतशब्देन समृद्ध्य लुब्धः मृगमिव अवधीः अनार्य इति मम आर्याः पुत्र विक्रायकं ध्रुवं विकरिष्यन्ति रत्यासु सुरापं ब्राह्मणं यथा अहो दुःखम् अहो कृष्णं यत्र वाचः क्षमे तव दुःखम् एवं विधं प्राप्तं पुरा कृतम् इव अशुभं चिरं खलु मया पापे त्वं पापेन अभिरक्षिता अज्ञानादुपसम्पन्ना रज्जुः उद्बन्धनी यथा रममाणः त्वया सार्धं मृत्युं त्वां न लक्ष्यये बालः रहसि हस्तेन कृष्णसर्पमिव अस्पृशं तं तु मां जीवलोको अयं नूनम् आक्रोष्टुमर्हति मया हि अपितृकः पुत्रः स महात्मा दुरात्मना बालिशः बदकामात्मा राजा दशरथः भृशं स्त्रीकृते यः प्रियं पुत्रं वनं प्रस्थापयिष्यति वेदैश्च ब्रह्मचर्यैश्च गुरुभिश्च उपकर्षितः भोगकाले महत्कृष्णं पुनरेव प्रपत्स्यते न अलं द्वितीयं वचनं पुत्रः मां प्रतिभाषितुं स वनं प्रव्रजेति उक्तः वनं प्रव्रज इति उक्तः बाडमित्येव वक्ष्यति यदि मे राघवः कुर्याद् वनं गच्छ इति च उदितः प्रतिकूलं प्रियं मे स्यात् न तु वत्सः करिष्यति राघवे हि वनं प्राप्ते सर्वलोकस्य धिक्कृतं मृत्युः आच्छमनीयं मां नयिष्यति यमक्षयं मृते मयि गते रामे वनं मनुजपुङ्गवे इष्ठे मम जने शोके अशेषे किं पापं प्रतिपत्स्यते कौसल्यामां च रामं च पुत्रौ च यदि हास्यति दुःखानि असहति देवी मामेव अनुगमिष्यति कौसल्यां च सुमित्रां च मां च पुत्रैः त्रिभिः सह प्रक्षिप्य नरके सा त्वं कैकेयी सुखिता भव मया रामेण च त्यक्तं शाश्वतं सत्कृतं गुणैः इक्ष्वाकुकुलम् अक्षोभ्यम् आकुलं पालयिष्यसि प्रियं चेत् भरतस्य एतद् रामप्रव्राजनं भवेत् मास्मभे भरतः कार्षीत् प्रेतकृत्यं गतायुषः मृते मयि गते रामे वनं पुरुषपुङ्गवे स इदानीं विधवा राज्यं स पुत्रा कारयिष्यसि त्वं राजपुत्री दैवेन न्यवसः मम वेश्मनि अकीर्तिश्च अतुला लोके ध्रुवः परिभवश्च मे सर्वभूतेषु च अवज्ञा यथा पापकृतः तथा कथं रथैः विभुः यात्वा गज अश्वैश्च मुहुर्मुहुः पद्भ्यां रामः महारण्ये वत्सः मे विचरिष्यति यस्य च आहारसमये सूदाः कुण्डलपधारिणः अहं पूर्वाः पचन्ति स्म प्रसन्नाः पानभोजनं स कथं नु कषायाणि तिक्तानि कटुकानि च भक्षयन् मन्यमाहारं सुतः मे वर्तयिष्यति महार्घवस्त्रसम्बद्धः भूत्वा चिरसुख उचितः काषाय परिधानस्तु कथं रामः भविष्यति कस्य इदं दारुणं वाक्यम् एवं विधम् अपि ईरितं रामस्य अरण्यगमनं भरतस्य अभिषेचनं दिगस्तु योषितः नाम शठाः स्वार्थपरायणाः न ब्रवीमि श्रियः सर्वाः भरतस्य एव मातरम्
अनर्थभावे अर्थपरे नृशंसे मम अनुतापाय निवेशिता असि किम् अप्रियं पश्यसि मन्निमित्तं हितानुकारिणी अथवापि रामे परित्यजेयुः पितरो अपि पुत्रान् भार्याः पतींश्चापि कृत अनुरागाः कृष्णं हि सर्वं कुपितं जगत् स्यात् दृष्ट्वा एव रामं व्यसने निमग्नम् अहं पुनः देवकुमाररूपम् अलङ्कृतं तं सुतम् आव्रजन्तं नन्दामि पश्यन्निव दर्शनेन भवामि दृष्ट्वा एव पुनः युवा इव विना हि सूर्येण भवेत् प्रवृत्तिः अवर्षता वज्रधरेण वापि रामं तु गच्छन्तं इतः समीक्ष्य जीवेत् न कश्चित् तु इति वचेतना मे विनाशकामम् अहिताम् अमित्रम् आवासयं मृत्युमिव आत्मनः त्वाम् चिरंबत अंकेन धृतासि सर्पी महाविशातेन हतो अस्मि मोहात् मया च रामेण सलक्ष्मणेन प्रशास्तु हीनः भरतस्त्वया सह पुरं च राष्ट्रं च निहत्य बान्धवान् मम अहितानां च भव अभिहर्षिणी नृशंसवृद्धे व्यसनप्रहारिणी प्रसह्यवाक्यं यदि इह अद्य भाषसे न नामते तेन मुखात् पतन्ति अधः विशीर्यमाणाः दशनाः सहस्रदा न किञ्चित् अहम् आहितम् अप्रियं वचः न वेत्ति रामः परुषाणि भाषितुं कथं तु रामे हि अभिरामवादिनी ब्रवीषि दोषान् गुणनित्यसम्मते प्रताम्य वा प्रज्वल वा प्रणश्य वा सहस्रशः वा स्फुटितां महीं व्रज न ते करिष्यामि वचः सुदारुणं मम अहितं कैकेय राजपांसने क्षुर उपमां नित्यम् असत्प्रियं वदा प्रहृष्टभावां स्वकुल उपघातिनी न जीवितुं त्वां विषहे अमनोरमां दिदक्षमाणां हृदयं स बन्धनं न जीवितं मे अस्ति कुतः पुनः सुखं विना आत्मजेन आत्मवतां कुतो रतिः मम अहितं देवि न कर्तुमर्हसि स्पृशामि पादौ अपि ते प्रसीद मे स भूमिपालः विलपन् अनाथवत् स्त्रिया गृहीतः हृदये अतिमात्रया पपातदेव्याः चरणौ प्रसारितौ उभौ असंप्राप्य यथा आतुरः तथा इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 12 सर्गः। सीतारामाभ्यां नमः। 13 सर्गः। अत अर्हं महाराजं शयानम् तथा उचितं ययातिम् इव पुण्यान्ते देवलोकात् परिच्युतम् अनर्थरूप असिद्धार्था हि अभीता भयदर्शिनी पुनराकारयामास तमेव वरम् अङ्गना त्वं कत्तसे महाराज सत्यवादी दृढव्रतः मम च इदं वरं कस्मात् विदारयितुम् इच्छसि एवमुक्तस्तु कैकेय्या राजा दशरथः तदा प्रत्युवाच ततः क्रुद्धः मुहूर्तं विह्लवन् इव मृते मयि गते रामे वनं मनुजपुङ्गवे हन्त अनार्ये मम अमित्रे सखामा सुखिनी भव स्वर्गे अपि खलु रामस्य कुशलं दैवतैः अहं प्रत्यादेशात् अभिहितं धारयिष्ये कथं बत कैकेय्याः प्रियकामेन रामः प्रव्राजितो वनं यदि सत्यं ब्रवीमि एतत् तद् असत्यं भविष्यति अपुत्रेण मया पुत्रः श्रमेण महता महान् रामः लब्धः महातेजाः स कथं त्यज्यते मया शूरश्च कृतविद्यश्च जितक्रोधः क्षमापरः कथं कमलपत्राक्षः मया रामः विवास्यते कथम् इन्दीवरश्यामं दीर्घबाहुं महाबलम् अभिरामम् अहं रामं स्थापयिष्यामि दण्डकान् सुखानाम् उचितस्य एव दुःखैः अनुचितस्य च दुःखं नाम अनुपश्येयं कथं रामस्य धीमतः यदि दुःखम् अकृत्वा तु मम संक्रमणं भवेत् दुःखार्हस्य रामस्य तथा सुखम् अवाप्नुयां नृशंसे पापसङ्कल्पे रामं सत्यपराक्रमं किं विप्रियेण कैकेयी प्रियं योजयसे मम अकीर्तिः अतुला लोके ध्रुवं परिभविष्यति तथा विलपतः तस्य परिभ्रमितचेतसः
अस्तम् अभ्यागतं सूर्यः रजनी च अभ्यवर्तत सा त्रियामा तदा आर्तस्य चन्द्रमण्डलमण्डिता राज्ञः विलपमानस्य न व्यवासत शर्वरी सदा एव उष्णं विनिश्वस्य वृद्धः दशरथः नृपः विललाप आर्तवद्दुःखं गगन आसक्तलोचनः न प्रभातं त्वया इच्छामि निशे नक्षत्रभूषिते क्रियता मेदया भद्रे मया अयं रचितः अञ्जलिः अथवा गम्यतां शीघ्रं न अहमिच्छामि निर्गृणां निशंसां कैकेयीं द्रष्टुं यत्कृते व्यसनं मम एवमुक्त्वा ततो राजा कैकेयीं संयत अञ्जलिः प्रसादयामास पुनः कैकेयीं राजधर्मवित् साधुवृत्तस्य दीनस्य त्वद्गतस्य गतायुषः प्रसादः क्रियतां भद्रे देवी राज्ञः विशेषतः शून्येन खलु शुश्रोणि मया इदं समुदाहृतं कुरु साधु प्रसादं मे बाले सहृदया हि असि प्रसीद देवी रामः मे त्वद्दत्तं राज्यमव्ययं लभताम् असितापाङ्गे यशः परम् अवाप्स्यसि मम रामस्य लोकस्य गुरूणां भरतस्य च प्रियम् एतद् गुरुश्रोणि कुरु चारुमुख ईक्षणे विशुद्धभावस्य हि दुष्टभावा दीनस्य ताम्र अश्रुकलस्य राज्ञः श्रुत्वा विचित्रं करुणं विलापं भर्तुः नृशंसा न चकार वाक्यं ततः स राजा पुनरेव मूर्छितः प्रियाम् अतुष्टां प्रतिकूलभाषिणीं समीक्ष्य पुत्रस्य विवासनं प्रति चितौ विसज्ञः निपपात दुःखितः इतीव राज्ञः व्यदितस्य सा निशा जगाम घोरं श्वचतः मनस्विनः विबोध्यमानः प्रतिबोधनं तदा निवारयामास स राजसत्तमः इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 13 सर्गः सीतारामाभ्यां नमः 14 सर्गः पुत्रशोकार्दितं पापाविसज्ञं पतितं भुवि विचेष्टमानम् उत्प्रेक्ष्य ऐक्ष्वाकम् इदमब्रवीत् पापं कृत्वा एव किमिदं मम संश्रुत्य संश्रवं शेषे शिथितले सन्नः स्थितायां स्थातुं त्वम् अर्हसि आहुः सत्यं हि परमं धर्मं धर्मविदो जनाः सत्यमाश्रित्य च मया त्वं धर्मं प्रतिचोदितः संश्रुत्य शैब्यः शेनाय स्वां तनुं जगतीपतिः प्रदाय पक्षिणे राजा जगामगतिमुत्तमा तथा हि अलर्कः तेजस्वी ब्राह्मणे वेदपारगे याजमाने स्वके नेत्रे उद्धृत्य अविमना ददौ सरितां तोपतिः स्वल्पां मर्यादां सत्यमन्वितः सत्यानुरोधात् समये वेलां स्वां न अतिवर्तते सत्यमेकपदं ब्रह्म सत्ये धर्मः प्रतिष्ठितः सत्यमेव अक्षया वेदाः सत्येन अवाप्यते परं सत्यं सम् अनुवर्तस्व यदि धर्मे धृतामतिः स वरः सफलः मे अस्तु वरदः हि असि सत्तम धर्मस्य एव अभिकामार्थं मम चैव अभिचोदनात् प्रव्राजय सुतं रामं त्रिः खलु त्वां ब्रवीमि अहं समयं च मम आर्य इमं यदि त्वं न करिष्यसि अग्रतः ते परित्यक्ता परित्यक्ष्यामि जीवितम् एवं प्रचोदितः राजा कैकेय्या निर्विशङ्कया नाशकृत पाशम् उन्मोक्तुं बलिः इन्द्रकृतं यथा उद्भ्रान्तहृदयश्चापि विवर्णवदनः अभवत् स दुर्यः वै परिस्पन्दन युगचक्रान्तरं यथा विकलाभ्यां च नेत्राभ्याम् अपश्यन्निव भूमिपः कृष्णाधैर्येण संस्तभ्य कैकेय्यमिदमब्रवीत् यस्ते मन्त्रकृतः पाणिः अग्नौ पापे मया धृतः संत्यजामि स्वजं चैव तव पुत्रं सहत्वया प्रयाता रजनी देवी सूर्यस्य उदयनं प्रति अभिषेकाय हि जनः त्वरयिष्यति मां ध्रुवं रामाभिषेकसंभारैः तदर्थम् उपकल्पितैः रामः कारयितव्यः मे मृतस्य सलिलक्रियां सपुत्रया त्वया नैव कर्तव्या सलिलक्रिया व्याहन्तस्य अशुभाचारे यदि राम अभिषेचनं न शक्तः अद्य अस्मि अहं दृष्ट्वा पूर्वं तथा मुखं हतहर्षं तथा आनन्दं पुनः जनम् अवाङ्मुखं तां तथा ब्रुवतस्तस्य भूमिपस्य महात्मनः प्रभाता शर्वरी पुण्या चन्द्रनक्षत्रमालिनी ततः पापसमाचारा कैकेयी पार्थिवं पुनः उवाच परुषं वाक्यं वाक्यज्ञा रोषमूर्छिता किमिदं भाषसे राजन् वाक्यं गररुज उपमम्
आनाययितुम् अक्लिष्टं पुत्रं राममिह अर्हसि स्थाप्य राज्ये मम सुतं कृत्वा रामं वनेचरं निस्सपत्नां च मां कृत्वा कृतकृत्यः भविष्यसि स तुन्न इव तीक्ष्णेन प्रचोदेन हयोत्तमः राजा प्रचोदितः अभीक्ष्णं कैकेय्य वाक्यमब्रवीत् धर्मबन्धेन बद्धोऽस्मि नष्टा च मम चेतना ज्येष्ठं पुत्रं प्रियं रामं द्रष्टुमिच्छामि धार्मिकं ततः प्रभातां रजने मुदिते च दिवाकरे पुण्ये नक्षत्रयोगे च मुहूर्ते च समागते वसिष्ठः गुणसम्पन्नः शिष्यैः परिवृतः तदा उपगृह्य आशु संवारान् प्रविवेश पुरोत्तमं सिक्तसम्मार्जितपदां पताक उत्तमभूषितां संहृष्टमनुज उपेतां समृद्धिविपण आपणां महोत्सवसमायुक्तां रागवार्ते उत्सुकां चन्दन अगरुधूपैश्च सर्वतः परिधूमितां तां पुरीं समतिक्रम्य पुरन्दरपुरोपमां ददर्श अन्तःपुरं श्रीमान् नानाध्वजगुणायुतं पौरजानपदाकीर्णं ब्राह्मणैः उपशोभितं यष्टिमद्भिः सुसम्पूर्णं सदश्वैः परमार्चितैः तदन्तःपुरमासाद्य व्यतिचक्राम तं जनं वसिष्ठः परमप्रीतः परमर्षिभिः आवृतः स तु अपश्यद् विनिष्क्रान्तं सुमन्त्रं नाम च सारथिं द्वारे मनुजसिंहस्य सचिवं प्रियदर्शनं तम् उवाच महातेजाः सूतपुत्रं विशारदं वसिष्ठः क्षिप्रमाचश्व नृपतेः माम् इह आगतम् इमे गङ्गोदकघटाः सागरेभ्यः काञ्चनाः औदुम्बरं भद्रपीठम् अभिषेकार्थम् आहृतम् सर्वबीजानि गन्धाश्च रत्नानि विविधानि च क्षौद्रं दधिघृतं लाजा दर्भाः सुमनसः पयः अष्टौ च कन्यारुचिराः मत्तश्च वरवारणः चतुरश्वः रथः श्रीमान् निस्त्रिंशः धनुरुत्तमम् वाहनं नरसंयुक्तं छत्रं च शशिसन्निभं श्वेते च वालव्यजने भृङ्गारं च हिरण्मयं हेमदामपिनद्दश्च ककुद्मान् पाण्डुरो वृषः केसरी च चतुर्दंशः हरिश्रेष्ठः महाबलः सिंहासनं व्याघ्रतनुः समिदश्च हुताशनः सर्वे वादित्रसङ्गाश्च वेश्याश्च अलङ्कृताः स्त्रियः आचार्याः ब्राह्मणा गावः पुण्याश्च मृगपक्षिणः पौरजानपदश्रेष्ठाः नैगमाश्च गणैः सह एते जान्ये च बहवः प्रीयमाणाः प्रियंवदाः अभिषेकाय रामस्य सगतिष्ठन्ति पार्थिवैः त्वरयस्व महाराजं यदा समुदिते अहनि पुष्ये नक्षत्रयोगे च रामः राज्यम् अवाप्नुयात् इति तस्य वचः श्रुत्वा सूतपुत्रः महाबलः स्तुवन् नृपतिशार्दूलं प्रविवेशनिवेशनं तं तु पूर्वोदितं वृद्धं द्वारस्थाः राजसम्मताः न शेकुः अभिसंरोद्धुं राज्ञः प्रियचिकीर्षवः स समीपस्थितः राज्ञः ताम् अवस्थाम् आजज्ञिवान् वाग्भिः परमतुष्टाभिः अभिष्ठोतुं प्रचक्रमे ततः सूतः यथा पूर्वं पार्थिवस्य निवेशने सुमन्त्रः प्राञ्जलिर्भूत्वा तुष्टाव जगदीपतिं यदा नन्दति दे तेजस्वी सागरः भास्करोदये प्रीतः प्रीतेन मनसा तथा नन्दयनः ततः इन्द्रम् अस्यां तु वेलायाम् अभिष्टुष्टाव मातलिः सः अजयत् दानवान् सर्वान् तथा त्वां बोधयामि अहं वेदाः सह अङ्गाः विद्याश्च यथा हि आत्मभुवं प्रभुं ब्रह्माणं बोधयन्ति अद्य तथा त्वां बोधयामि अहम् आदित्यः सह चन्द्रेण यथा भूतधरां शुभां बोधयति अद्य पृथिवीं तथा त्वां बोधयामि अहम् उत्तिष्ठ सुमहाराज कृतकौतुकमङ्गलः विराजमानः वपुषा मेरोः इव दिवाकरः सोमसूर्यौ च काकुत्स्थ शिव वैश्रवणौ अपि वरुणश्च अग्नि इन्द्रश्च विजयं प्रदिशन्तु ते गता भगवती रात्रिः कृत्यम् इदं तव बुद्ध्यस्व नृपशार्दूल कुरु कार्यम् अनन्तरम् उदतिष्ठत रामस्य समग्रम् अभिषेचनं पौरजानपदाश्चापि नैगमश्च कृताञ्जलिः स्वयं वसिष्ठः भगवान् ब्राह्मणैः सह तिष्ठति क्षिप्रम् आज्ञप्यतां राजन् राघवस्य अभिषेचनं यथा हि अपालाः प्रशवः यथा सेना हि अनायकाः
यदा चन्द्रं विना रात्रिः यथा गावक विना वृषम् एवं हि भविता राष्ट्रं यत्र राजा न दृश्यते एवं तस्य वचः श्रुत्वा शान्तो पूर्वमिव अर्थवत् अभ्यकीर्यथ शोकेन भूय एव महीपतिः ततस्तु राजा तं सूतं सन्नहर्षः सुतं प्रति शोकरक्तेक्षणः श्रीमान् उद्वीच्य उवाच धार्मिकः वाक्येस्तु खलु मर्माणि मम भूयः निकृन्तसि सुमन्त्रः करुणं श्रुत्वा दृष्ट्वा दीनं च पार्थिवं प्रगृहीत अञ्जलिः किञ्चित् तस्माद्देशात् अपाक्रमत् यदा वक्तुं स्वयं दैत्यान् न शशाक दैन्यान् न शशाक महीपतिः तदा सुमन्त्रं मन्त्रज्ञा कैकेयी प्रत्युवाचः सुमन्त्र राजा रजनीं रामहर्षसमुत्सुकः प्रजागर परिश्रान्तः निद्रावशम् उपागतः तद्गच्छ त्वरितं सूत राजपुत्रं यशस्विनं रामं मानय भद्रं ते न अत्र कार्या विचारणा अश्रुत्वा राजवचनं कथं गच्छामि भामिनी तश्रुत्वा मन्त्रिणः वाक्यं राजा मन्त्रिणमब्रवीत् सुमन्त्र रामं द्रक्ष्यामि शीघ्रम् आनय सुन्दरं सा मन्यमानः कल्याणं हृदयेन ननन्द च निर्जगाम च स प्रीत्या त्वरितः राजशासनात् सुमन्त्रः चिन्तयामास त्वरितं चोदितः तया व्यक्तं रामाभिषेकार्थे इह आयास्यति धर्मराट् इति सूतः मतिं कृत्वा हर्षेण महता पुनः निर्जगाम महातेजा राघवस्य दिदृक्षया सागर ह्रदसङ्काशात् सुमन्त्रः अन्तःपुरात् शुभात् निष्क्रम्य जनसंवादं ददर्श द्वारमग्रतः ततः पुरस्तात् सहसा विनिसृतः महीपते द्वारगतान् विलोकयन् ददर्श पौरान् विविधान् महाधनान् उपस्थितान् द्वारम् विपेत्य विष्टितान् इत्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 14 सर्गः सीतारामाभ्यां नमः। सर्गः ते तु तां रजनीमुष्य ब्राह्मणाः वेदपारगाः उपतस्तुः उपस्थानं सह राजपुरोहिताः अमात्याः बलमुख्याश्च मुख्याये निगमस्य च राघवस्याभिषेकार्थं प्रीयमाणाः सुसङ्गताः उदिते विमले सूर्ये पुष्ये च अभ्यागते अहनि लग्ने कर्कटके प्राप्ते जन्म रामस्य च स्थिते अभिषेकाय रामस्य द्विजेन्द्रैः उपकल्पितं काञ्चना जलकुम्पाश्च भद्रपीठं सुअलङ्कृतं रथश्च सम्यगास्तीर्णाः भास्वता व्याघ्रचर्मणा गङ्गा यमुनयोः पुण्यात् सङ्गमात् आहृतं जलं यश्च अन्याः सरितः पुण्याहृदाः कूपाः सरांसि च प्राग्वहाः च ऊर्ध्ववाहाश्च तिर्यग्वाहाश्च क्षीरिणः ताभ्यश्चैव आहृतं तोयं समुद्रेभ्यश्च सर्वशः क्षौद्रं दधि घृतं लाजा दर्भाः सुमनसपयः अष्टौ च कन्यारुचिरा मत्तश्च वरवारणाः स जलाः क्षीरिभिः छिन्ना घटाः काञ्चनराजिताः सजलाः क्षीरिभिः छन्नाघटाः काञ्चनराजताः पद्म उत्पलयुता भान्ति पूर्णाः परमवारिणा चन्द्रांशु विकचप्रख्यं पाण्डुरं रत्नभूषितं सज्जं तिष्ठति रामस्य वालव्यजनमुत्तमं चन्द्रमण्डलसङ्काशं मातपत्रं च पाण्डुरं सज्जं दितिकरं श्रीमदभिषेकपुरस्सरं पाण्डुरश्च वृषः सज्जः पाण्डुर अश्व संस्थितः वादित्राणि च सर्वाणि वन्दिनश्च तथा परे इक्ष्वाकूणां यदा राज्ये सम्भ्रियेत अभिषेचनं तथा जातीयमादाय राजपुत्र अभिषेचनं ते राजवचनात् तत्र समवेता महीपतिम् अपश्यन्तः ब्रुवन् कः अनुराज्ञः नः प्रतिवेदयत् न पश्यामश्च राजानं मुदितश्च दिवाकरः यव्वराज्याभिषेकश्च सज्जः रामस्य धीमतः इति तेषु ब्रुवाणेषु सर्वान् स्थान् महीपतीन् अब्रवीतानिदं वाक्यं सुमन्त्रः राज्यसत्कृतः रामं राज्ञः नियोगेन त्वरया प्रस्थितः हि अहं पूज्याः राज्ञः भवन्तश्च रामस्य तु विशेषतः अयं पृच्छामि वचनात् सुखम् आयुष्मताम् अहं राज्ञः सम्प्रति बुद्धस्य च
अनागमनकारणम् इत्युक्तवन्तः पुरद्वारम् आजगाम पुराणवित् सदासक्तं च तद्वेश्म सुमन्त्रः प्रविवेशः तुष्टावस्य तदा वंशं प्रविश्य च विशाम्पतेः शयनीयं नरेन्द्रस्य तदा आसाद्य व्यतिष्ठथ सः अत्यासाद्य तु तद्वेश्म तिरस्करिणम् अन्तरा आशीर्भिः गुणयुक्ताभिः अभितुष्टावराघवं सोमसूर्यौ च काकुस्थ शिववैश्रवणौ अपि वरुणश्च अग्नीन्द्रश्च विजयं प्रदिशन्तु ते गता भगवती रात्रिः अहः शिवम् उपस्थितं बुद्ध्यस्व राजशार्दूल कुरु कार्यमनन्तरं ब्राह्मणाः बलमुख्याश्च नैगमाश्च आगतास्तु इह दर्शनं ते अभिकाक्षन्ते प्रतिबुद्धस्व राघव स्तुवन्तं तं तदा सूतं सुमन्त्रं मन्त्रकोविदं प्रतिबुद्ध्य ततो राजा इदं वचनमब्रवीत् रामं मानय सूत इति यद् अस्य अभिहितः मया किमिदं कारणं येन मम आज्ञा प्रतिवाक्यते न चैव प्रसुप्तः अहम् आनय इह आशु राघवम् इति राज्ञा दशरथः सूतं तत्र अन्वशात् पुनः स राजवचनं श्रुत्वा शिरसा प्रतिपूजितं निर्जगाम नृप आवासात् मन्यमानः प्रियं महत् प्रपन्नः राजमार्गं च पताकध्वजशोभितं हृष्टः प्रमुदितः सूतः जगाम आशु विलोकयन् स सूतः तत्र शुश्राव राम अधिकरणाः कथाः अभिषेचन संयुक्ताः सर्वलोकस्य हृष्टवत् ततो ददर्श रुचिरं कैलाससदृशप्रभं रामवेश्म सुमन्त्रस्तु शक्रवेश्म समप्रभं महाकपाटपिहितं वितर्दिशत शोभिनं काञ्चन प्रतिमयेकाग्रं मणिविद्रुमतोरणं शारदाभ्रगणप्रख्यं दीप्तं मेरुगुहासमं मणिभिः वरमाल्यानां सुमहद्भिः अलङ्कृतं मुक्तामणिभिः आकीर्णं चन्दन अगरूभूषितं गन्धान् मनोज्ञान् विसृजत् दार्दुरं शिखरं यथा सारसैः च मयूरैश्च विनदद्भिः विराजितं सुकृत ईहामृगाकीर्णम् उत्कीर्णं भक्तिभिः तथा मनश्चक्षुश्च भूतानाम् आददत् तिग्मतेजसा चन्द्रभास्करसङ्काशं कुबेरभवनोपमं महेन्द्रधामप्रतिमं नानापक्षिसमाकुलं मेरुशृङ्गसमं सूतः रामवेश्म ददर्शः उपस्थितैः समाकीर्णं जनैः अञ्जलिकारिभिः उपादाय समाक्रान्तैः तदा जानपदैर्जनैः राम अभिषेक सुमुखैः उन्मुखैः समलङ्कृतं महामेघ समप्रख्यम् उदग्रं सुविराजितं नानारत्नसमाकीर्णं कुब्जकैः अपि च आवृतं सवाजियुक्तेन रतेन सारथिः समाकुलं राजकुलं विराजयन् वरूथिना राजगृह अभिपातिना पुरस्य सर्वस्य मनांसि हर्षयन् ततः समासाद्य महाधनं महत् प्रकृष्टरोमास बभूव सारथिः मृगैः मयूरैश्च समाकुल उल्बणं गृहं वरार्हस्य शचीपतेः इव स तत्र कैलासनिभाः स्व अलङ्कृताः प्रविश्य कक्ष्याः 13 आलयोपमाः प्रियान् वरान् राममते स्थितान् बहून् विपोह्य शुद्ध अन्तम् उपस्थितौ रथी स तत्र शुश्राव च हर्षयुक्ता राम अभिषेक अर्थकृतां जनानां नरेन्द्रसूनोः अभिमङ्गलार्तीः सर्वस्य लोकस्य गिरप्रहृष्टाः महेन्द्रसद्मप्रतिमं च वेश्म रामस्य रम्यं मृगपक्षिजुष्टं ददर्श मेरोरिव शृङ्गमुच्छं विभ्राजमानं प्रभया सुमन्त्रः अभिस्थितैः अञ्जलिकारिभिश्च स उपायनैः जानपदैर्जनैश्च कोट्याः परार्धैश्च विमुक्तयानैः समाकुलं द्वारपदं ददर्श ततो महामेघमहीधर आभं प्रभिन्नम् अति अंकुशम् अत्यसह्यं राम उपवाह्यं रुचिरं ददर्श शत्रुञ्जयं नागम् उदग्रकायं सुअलङ्कृतान् स अश्वरथान् स कुञ्जरान् अमात्य मुख्यांश ददर्श वल्लभान्
व्यपोह्य सूतः सहितान् समन्ततः समृद्धम् अन्तःपुरम् आविवेश ततो अद्रिकूट अचलमेघसन्निभं महाविमान उपमवेश्मसंयुतम् अवार्यमाणः प्रविवेश सारथिः प्रभूतरत्नं मकरो यथा अर्णवम् इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 15 सर्गः। सीतारामाभ्यां नमः। 16 सर्गः। स तदन्तःपुरद्वारं समतीत्य जनाकुलं प्रविविक्तां ततः कक्ष्यामास साधपुराणवित् पासकार्मुकबिभ्रद्भिः युवभिः मुष्टकुण्डलैः अप्रमादिभिः एकाग्रैः स्व अनुरक्तैः अधिष्ठितां तत्र काषायिणः वृद्धान् वेत्रपाणीन् सुअलङ्कृतान् ददर्श विष्टितान् द्वारि स्त्री अध्यक्षान् सुसमाहितान् ते समेत्य समायान्तं रामप्रियचिकीर्षवः सहसा उत्पतिताः सर्वे हि आसनेभ्यः स सम्भ्रमाः तानुवाच विनीतात्मा सूतपुत्रः प्रदक्षिणः क्षिप्रमाख्यात रामाय सुमन्त्रः द्वारि तिष्ठति ते रामम् उपसंगम्य भर्तुः प्रियचिकीर्षवः सखभार्याय रामाय क्षिप्रमेव आचचिक्षिरे प्रतिवेदितम् आज्ञाय सूतम् अभ्यन्तरं पितुः तत्रैव आनाययामास राघवः प्रियकाम्यया तं वैष्णवसङ्काशम् उपविष्टं सुअलङ्कृतं ददर्श सूतः पर्यङ्के सवर्णे स उत्तरच्छदे वराह रुधिर आभेण शुचिना च सुगन्धिना अनुलिप्तं परार्घ्येन चन्दनेन परन्तपं स्थितया पार्श्वतश्चापि वालव्यजनहस्तया उपेतं सीतया भूयः चित्रया शशिनं यथा तं तपन्तम् इव आदित्यम् उपपन्नं स्वतेजसा ववन्दे वरदं वन्दी विनयज्ञः विनीतवत् प्राञ्जलिः सुमुखं दृष्ट्वा विहारशयन आसने राजपुत्रम् उवाच इदं सुमन्त्रः राजसत्कृतः कौसल्या सुप्रजा राम पिता त्वां द्रष्टुमिच्छति महिष्यापि हि कैकेय्या गम्यतां तत्र माचिरम् एवमुक्तस्तु सम्प्रहृष्टः नरसिंहः महाद्युतिः ततः सम्मानयामास सीतामिदमुवाचः देवी देवश्च देवी च समागम्य मदन्तरे मन्त्र्येते ध्रुवं किञ्चित् अभिषेचन संहितं लक्षयित्वा हि अभिप्रायं प्रियकामा सुदक्षिणा संचोदयति राजानं मदर्थम् असितेक्षणा सा प्रहृष्टा महाराजं हितकामा अनुवर्तिनी जननी च अर्थकामा मे कैकेय्याधिपतेः सुता दिष्टया खलु महाराजः महिष्या प्रियया सख सुमन्त्रं प्राहिणोत् दूतम् अर्थकामकरं मम यादृशी परिषत् तत्र तादृशः दूतागतः ध्रुवम् अद्य एव मां राजा यव्वराजे अभिषेक्ष्यति हन्त शीघ्रमितः गत्वा द्रक्ष्यामि च महीपतिं सख त्वं परिवारेण सुखमास्व रमस्व च पति सम्मानिता सीता भर्तारमसितेक्षणा आद्वारम् अनुबभ्राज मङ्गलानि अभिदद्युषी राज्यं द्विजातिभिः जुष्टं राजसूय अभिषेचनं कर्तुम् अर्हति ते राजा वासवस्य इव लोककृत दीक्षितं व्रतसम्पन्नं वर अजिनधरं शुचिं कुरङ्गशृङ्गपाणिं च पश्यन्ति त्वां भजाम्यहं पूर्वां दिशं वज्रधरः दक्षिणां पातु मे ते यमः वरुणः पश्चिमाम् आशां धनेशः तु उत्तरां दिशम् अतः सीताम् अनुज्ञाप्य कृतकौतुकमङ्गलः निश्चक्राम सुमन्त्रेण सह रामः निवेशनात् पर्वतातिवरिष्क्रम्य सिंहः गिरिगुह आशयः लक्ष्मणं द्वारि स अपश्यत् प्रक्व अञ्जलिपुटं स्थितम् अतः मध्यमकक्षायां समागच्छन् सुहृज्जनैः स सर्वान् प्रार्थिनः दृष्ट्वा समेत्य प्रतिनन्द्य च ततः पावकसङ्काशमारुरोह रथोत्तमं वैयाग्रं पुरुषव्याघ्रः राजनन्दनः मेघनादम् असम्बादं मणिहेम विभूषितं मुष्णन्तम् इव चक्षुंषि प्रभया मेरुवर्चसं करेणु शिशुकल्पैश्च युक्तं परमवाजिभिः हरियुक्तं सहस्राक्षः रथम् इन्द्र इव आशुगम् प्राययौ तूर्णमास्ताय राघवः ज्वलितश्रिया स पर्जन्यैव आकाशे स्वनवान् अभिनादयन् निकेतान् निर्ययौ श्रीमान्
अभ्रात् इव चन्द्रमाः चित्रचामरपाणिस्तु लक्ष्मणः राघव अनुजः जुगोप भ्राता रथमास्थाय पृष्ठतः ततो हलहला शब्दः तुमुलः समजायत तस्य निष्क्रममाणस्य जनौगस्य समन्ततः ततो हयवरा मुख्याः नागाश्च गिरिसन्निभाः अनुजग्मुः तथा रामं शतशः सहस्रशः अग्रतश्चास्य सन्नद्धाः चन्दन अगरुभूषिताः खड्गचापधराः शूराः जग्मुः आशंसवः जनाः ततो वादित्रशब्दाश्च स्तुतिशब्दाश्च वन्दिना सिंहनादाश्च शूराणां ततः शुश्रुविरेपथि हर्म्यवातायनस्थाभिः भूषिताभिः समन्ततः कीर्यमाणः सुपुष्पभोगैः ययौ स्त्रीभिः अरिन्दमः रामं सर्व अनवद्याङ्ग्यः राम पिप्रीषया ततः वचोभिः अग्र्यैः हर्म्यस्ताः क्षितिश्चाश्च वमन्दिरे नूनं नन्दति ते माता कौसल्या मातृनन्दन पश्यन्ति सिद्धयां यात्रं त्वां पित्रयं राज्यम् उपस्थितं सर्वसीमन्तिनीभिश्च सीतां सीमन्तिनीं वराम् अमन्यन्त हि ताः नार्यः रामस्य हृदयप्रियां तया सुचरितं देव्याः पुरा नूनं महत्तपः रोहिणीव शशाङ्केन रामसंयोगमापः या इति प्रासादशृङ्गेषु प्रमदाभिः नरोत्तमः शुश्राव राजमार्गस्थः प्रियावाच सुबुधाहृताः सा राघवः तत्र तदा प्रलापान् शुश्रावलोकस्य समागतस्य आत्मा अधिकारा विविधाश्च वाचः प्रहृष्टरूपस्य पुरे जनस्य एष श्रियं गच्छति राघवो अद्य राजप्रसादात् विपुलं गमिष्यन् एते वयं सर्वस्व समृद्धकामाः येषामयं नः भविता प्रशास्ता लोभः जनस्यास्य यदेष सर्वं प्रपत्स्यते राष्ट्रम् इदं चिराय न हि अप्रियं किञ्चन जातु कश्चित् पश्येत् न दुःखं मनुजाधिपे अस्मिन् स घोषवद्भिः च हयैः सनागैः पुरस्सरैः स्वस्तिक सूतमागदैः महीयमानः प्रवरैश्च वादकैः अभिष्टुतः वैश्रवणः यथा ययौ करेणुमातङ्गस्त अश्वसङ्कुलं मातङ्गरथ अश्वसङ्कुलं महाजनौगैः परिपूर्णचत्वरं प्रभूतरत्नं बहुपुण्यं संचयं ददश रामः विपुलं महापतम् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे षोडश सर्गः सीतारामाभ्यां नमः सप्तदश सर्गः स रामः रथमास्थाय सम्प्रहृष्टसुहृज्जनः पताकाध्वजसम्पन्नं महार्घ अगरुदूपितम् अपश्यन्नगरं श्रीमान् नानाजनसमन्वितं सगृहैः अभ्रसङ्काशैः पाण्डुरैः उपशोभितं राजमार्गं ययौ रामः मध्येन अगरुदूपितं चन्दनानां च मुख्यानाम् अगरूणां च सञ्चयैः उत्तमानां च गन्धानां चौमकौशाम्बरस्य च अविद्धाभिः मुक्ताभिः उत्तमैः स्वाटिकैरपि शोभमानम् असम्बादं तं राजपथम् उत्तमं संवृत्तं विविधैः पुष्पैः भक्ष्यैः उच्च अवचैरपि तदर्श तं राजपथं दिवि देवपतिर्यथा दधि अक्षत हविः लाजैः धूपैर् अगरुचन्दनैः नानामाल्य उपगन्धैश्च सदा अभ्यर्चित चत्वरम् आशीर्वादान् बहून् शृण्वन् सुहृद्भिः समुदीरितान् यथार्हं चापि सम्पूज्य सर्वानेव नरान् ययौ पितामहैः आचरितं तथैव प्रपितामहैः अद्य उपादाय तं मार्गम् अभिषिक्तः अनुपालय यथा स्म पोषिताः पित्रा यथा सर्वैः पितामहैः ततः सुखतरं सर्वे रामे वत्स्याम राजनी अलम् अद्य हि भुक्तेन परम अर्थैः अलं च नः यदि पश्याम निर्यान्तं रामं राज्ये प्रतिष्ठितं ततो हि न प्रियतरं न अन्यत् किञ्चित् भविष्यति यथा अभिषेकः रामस्य राज्येन अमिततेजसः एतश्च अन्याश्च सुहृदाम् उदासीनः शुभाः कथाः आत्मसम्पूजनीः शृण्वन् ययौ रामो महापतम्
न हि तस्मात् मनः कश्चित् चक्षुषी वा नरोत्तमात् नरः शक्नोति अपाकृष्टुम् अतिक्रान्ते अपि राघवे यश्च रामं न पश्येत् तु यं च रामः न पश्यति निन्दितः सर्वलोकेषु स्व आत्मा अपि येनं विगर्हते सर्वेषु स हि धर्मात्मा वर्णानां कुरुते दयां चतुर्णां हि वयस्थानां तेन ते तम् अनुवृताः चतुष्पथान् देवपथान् चैत्यांश्च आयतनानि च प्रदक्षिणं परिहरन् जगाम नृपतेः सुतः स राजकुलमासाद्य मेघसङ्गोपमैः शुभैः प्रसादशृङ्गैः विविधैः कैलासशिखरोपमैः आवारयद्भिः गगनं विमानैः इव पाण्डुरैः वर्धमानग्रहैश्चापि रत्नजालपरिष्कृतैः तत्पृथिव्यां गृहवरं महेन्द्रसदनोपमं राजपुत्रः पितुर्वेश्म प्रविवेश श्रियाज्वलन् स कक्ष्या दन्विभिः गुप्ताः तिस्रः अतिक्रम्य वाजिभिः पदातिः अपरे कक्ष्ये द्वे जगाम नरोत्तमः स सर्वाः समतिक्रम्य कक्ष्याः दशरथात्मजः सन्निवार्य जनं सर्वं शुद्ध अन्तःपुरम् अत्यगात् तस्मिन् प्रविष्टे पितुरन्तिकं तदा जनः स सर्वाः मुदितः नृपात्मजे प्रतीक्षते तस्य पुनः स्म निर्गमं यथा उदयं चन्द्रमसः सरित्पतिः इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 17 सर्गः सीतारामाभ्यां नमः 18 सर्गः सददशासने रामः विषण्णं पितरं शुभे कैकेय्या सहितं दीनं मुखेन परिशुष्यत स पितुश्चरणौ पूर्वम् अभिवाद्य विनीतवत् ततो वन्दे चरणो कैकेय्याः सुसमाहितः राम इति उक्त्वा तु वचनं बाष्पपर्याकुलेक्षणः शशाक नृपतिः दीनः न ईक्षितुं न अभिभाषितुं तद् अपूर्वं नरपतेः दृष्ट्वा रूपं भयावहं रामो अपि भयम् आपन्नः पदा स्पृष्ट्वा इव पन्नगम् इन्द्रियैः अप्रहृष्टैः तं शोकसन्तापकर्षितं निःश्वसन्तं महाराजं व्यथित आकुलचेतसम् ऊर्मिमालिनम् अक्षोभ्यं क्षुभ्यन्तम् इव सागरम् उपप्लुतम् इव आदित्यम् उक्त अनृतं ऋषिं यथा अचिन्त्यकल्पं नृपतेः तं शोकम् उपधारयन् बभूव संरब्धतरः समुद्र इव पर्वणि चिन्तयामास चतुरः रामः पितृहिते रतः किं स्विद् अद्य एव नृपतिः न मां प्रति अभिनन्दति अन्यदा मां पिता दृष्ट्वा कुपितः अपि प्रसीदति तस्य मामद्य सम्प्रेक्ष्य किम् आयासः प्रवर्तते स दीन इव शोकार्तः विषण्णवदनद्युतिः कैकेयीम् अभिवाद्य एव रामः वचनमब्रवीत् कच्चित् मया न अपराध अज्ञानात् येन मे पिता कुपितः तन्मम आचक्ष्व त्वम् एव येनं प्रसादय अप्रसन्नमनाः किं नो सदा मां प्रतिवत्सलः विषण्णवदनः दीनः न हि मां प्रतिभाषते शरीरः मानसः वापि कच्चित् येनं न बाधते सन्तापः वा अभितापः वा दुर्लभं हि सदा सुखम् कच्चित् न किञ्चित् भरते कुमारे प्रियदर्शने शत्रुघ्ने वा महासत्त्वे मातॄणां वा मम अशुभम् अतोषयन् महाराजम् अकुर्वन् वा पितुर्वचः मुहूर्तम् अपि न इच्छेयं जीवितुं कुपिते नृपे यतो मूलं नरः पश्येत् प्रादुर्भावम् इह आत्मनः कथं तस्मिन् न वर्तेत प्रत्यक्षे सति दैवते कच्चित्ते परुषं किञ्चित् अभिमानात् पिता मम उक्तः भवत्या रोषेण येन अस्य लुलितं मनः एतदाक्षस्व मे देवी तत्त्वेन परिपृच्छतः किन्निमित्तम् अपूर्वोऽयं विकारः मनुजाधिपे एवमुक्ता तु कैकेयी राघवेण महात्मना उवाच इदं सुनिर्लज्जा दृष्टम् आत्महितं वचः न राजा कुपितः रामा व्यसनं नास्य किञ्चन किञ्चित् मनोगतं तु अस्य त्वद्भयात् न अनुभाषते प्रियं त्वामप्रियं वक्तुं वाणी न अस्य प्रवर्तते तद् अवश्यं त्वया कार्यं यद् अनेन आश्रुतं मम एष मह्यं वरं दत्त्वा पुरा माम् अभिपूज्य च स पश्चात् तप्यते राजा यथा अन्यः प्राकृतः तथा अतिसृज्य ददानि इति
वरं मम विशाम्पतिः स निरर्थं गतजले सेतुं बन्धितुम् इच्छति धर्ममूलम् इदं राम विदितं च सतामपि तत्सत्यं न त्यजेत् राजा कुपितः त्वत्कृते यथा यदि तद्वच्यते राजा शुभं वा यदि वा अशुभं करिष्यति ततः सर्वम् आख्यास्यामि पुनस्तु अहं यदि तु अभिहितं राज्ञा त्वयि तत् न विपत्स्यते ततो अहम् अभिदास्यामि न हि एष त्वयि वक्ष्यति एतत्तु वचनं श्रुत्वा कैकेय्या समुदाहृतम् उवाच व्यथितः रामः तां देवीं नृपसन्निधौ अहो धिङ्न अर्हसे देवी वक्तुं माम् ईदृशं वचः अहं हि वचनात् राज्ञः पथेयं य अपि पावके वच्चयेयं विषं तीक्ष्णं पतेयम् अपि च अर्णवे नियुक्तः गुरुणा पित्रा नृपेण च हितेन च तद्ब्रूहि वचनं देवी राज्ञः यदभिकाङ्क्षितं करिष्ये प्रतिजाने च रामो द्विः न अभिभाषते तम् आर्जव समायुक्तम् अनार्या सत्यवादिनं उवाच रामं कैकेयी वचनं वृषदारुणं पुरा देवासुरे युद्धे पित्रा ते मम राघव रक्षितेन वरौ दत्तौ स शल्येन महारणे तत्र मे याचितः राजा भरतस्य अभिषेचनं गमनं दण्डकारण्ये तव च अद्यैव राघव यदि सत्यप्रतिज्ञं त्वं पितरं कर्तुमिच्छसि आत्मानं च नरश्रेष्ठ मम वाक्यम् इदं शृणु सन्निदेशे पितुः तिष्ठ यथा अनेन प्रतिश्रुतं त्वया अरण्यं प्रवेष्टव्यं 9 वर्षाणि 5 च भरतश्च अभिषिच्येत यद् एतत् अभिषेचनं त्वदर्थे विहितं राज्ञा तेन सर्वेण राघव 7 च वर्षाणि दण्डक अरण्यम् आशितः अभिषेकम् इदं त्यक्त्वा जटाचीरधरो भव भरतः कौसलपतेः प्रशास्तो वसुधाम् इमां नानारत्नसमाकीर्णां स्ववाजिरथसङ्कुलाम् एतेन त्वां नरेन्द्रो अयं कारुण्येन समाप्लुतः शोकैः संक्लिष्टवदनः न शक्नोति निरीक्षितुम् एतत् कुरु नरेन्द्रस्य वचनं रघुनन्दन सत्येन महता राम तारयस्व नरेश्वरम् इतीव तस्यां परुषं वदन्त्यां न चैव रामः प्रविवेश शोकं प्रविव्यते चापि महानुभावः राजा च पुत्रव्यसन अभितप्तः इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 18 सर्गः सीतारामाभ्यां नमः 19 सर्गः तदप्रियम् अमित्रघ्नः वचनं वरणोपमं श्रुत्वा च विव्यते रामः कैकेयीं च इदमब्रवीत् एवमस्तु गमिष्यामि वनं वस्तुम् अहं तु इतः जटाचीरधरः राज्ञः प्रतिज्ञामनुपालयन् इदं तु ज्ञातुमिच्छामि किमर्थं मां महीपतिः न अभिनन्दति दुर्दर्शः यथा पूर्वम् अरिन्दमः मन्युः न च त्वया कार्यः देवी ब्रूमि तव अग्रतः यास्यामि भव सुप्रीता वनं चीरजटाधरः हितेन गुरुणा पित्रा कृतज्ञेन नृपेण च नियुज्यमानः विस्रब्धः किं न कुर्याम् अहं प्रियम् अलीकं मानसं तु एकं हृदयं दहते मम स्वयं यन्न आह मां राजा भरतस्य अभिषेचनम् अहं हि सीतां राज्यं च प्राणान् इष्टान् धनानि च हृष्टः भ्रात्रे स्वयं दद्यां भरताय अप्रचोदितः किं पुनः मनुजेन्द्रेण स्वयं पित्रा प्रचोदितः तव च प्रियकामार्थं प्रतिज्ञाम् अनुपालयन् तथा आश्वास्य ह्रीमन्तं किं तु इदं यन्महीपतिः वसुधासक्तनयनः मन्दम् अश्रूणि मुञ्चति गच्छन्तु चैव आनयितुं दूताः शीघ्रजवैः खयैः भरतं मातुलकुलात् अद्य एव नृपशासनात् दण्डकारण्यं एषः अहं गच्छामि एव हि सत्वरः अविचार्य पितुर्वाक्यं समावस्तुं 14 सा हृष्टा तस्य तद्वाक्यं श्रुत्वा रामस्य कैकेयी प्रस्थानं श्रद्धदाना सा त्वरयामास राघवम् एवं भवतु यास्यन्ति दूताः शीघ्रजवैः खयैः भरतं मातुलकुलात् इह आवर्तयितुं नराः तव तु अहं क्षमं मन्ये न उत्सुकस्य विलम्बनं राम तस्मात् इतः शीघ्रं वनं त्वं गन्तुमर्हसि व्रीडान्वितः स्वयं यच्च नृपः त्वां न अभिभाषते न एतत् किञ्चित् नरश्रेष्ठ मन्युः एषः अपनीयताम् यावत् त्वं न वनं यातः
पुरात् अस्मात् अतित्वरं पिता तावत् न ते राम स्नास्यते भोक्ष्यतेऽपि वा दिक् कष्टम् इति निश्वस्य राजा शोकपरिप्लुतः मूर्छितः न्यपतत् तस्मिन् पर्यङ्के हेमभूषिते रामो अपि उत्थाय राजानं कैकेय्या अभिप्रचोदितः केशया एव हतो वाजी वनं गन्तुं त्वरः कषया इव हतः वाजी वनं गन्तुं कृतत्वरः तदा प्रियं अनार्यायाः वचनं दारुणोदयं श्रुत्वा गतव्यतः रामः कैकेयीं वाक्यमब्रवीत् न अहम् अर्थपरः देवी लोकम् आवस्तुम् उत्सहे विद्धि मां ऋषिभिः तुल्यं विमलं धर्मम् आस्थितं यत्तत्र भवतः किञ्चित् शक्यं कर्तुं प्रियं मया प्राणानपि परित्यज्य सर्वथा कृतमेव तत् न हि अतः धर्मचरणं किञ्चिदस्ति महत्तरं यथा पितरि शुश्रूषा तस्य वा वचनक्रिया अनुक्तः अपि अत्र भवत्या वचनात् अहं वने वत्स्यामि विजने वर्षाणि इह 14 न नूनं मयि कैकेयी किञ्चिदाशंससे गुणान् यद्राजानम् अवोचः त्वं मम ईश्वरतरा सती यावत् मातरम् आपृच्छे सीतां च अनुनयामि अहं ततो अद्य एव गमिष्यामि दण्डकानां महद्वनं भरतः पालयेद् राज्यं शुश्रूषेत् च पितुः यथा तथा भवत्या कर्तव्यं स हि धर्मः सनातनः रामस्य तु वच श्रुत्वा वृषं दुःखगतः पिता शोकाद् अशक्नुवन् वक्तुं प्ररोद महास्वनं वन्दित्वा चरणौ राज्ञः विसञ्ज्ञस्य पितुः तदा कैकेय्याश्चापि अनार्यायाः निष्पपात महाद्युतिः स रामः पितरं कृत्वा कैकेयीं च प्रदर्शिनं निष्क्रम्य अन्तःपुरात् तस्मात् स्वं ददर्श सुहृज्जनं तं बाष्परिपूर्णाक्षः पृष्ठतो अनुजगामः लक्ष्मणः परमक्रुद्धः सुमित्रानन्दवर्धनः अभिषेचनिकं भाण्डं कृत्वा रामः प्रदक्षिणं शनैः जगाम स अपेक्षः दृष्टिं तत्र अविचालयन् न च अस्य महतीं लक्ष्मीं राज्यनाशः अपकर्षति लोककान्तस्य कान्तत्वात् शीतरश्मेः इव क्षयः न वनं गन्तुकामस्य त्यजतश्च वसुन्धरां सर्वलोक अतिगस्य इव लक्ष्यते चित्तविक्रिया प्रतिषिध्य शुभं छत्रं व्यजने च सुअलङ्कृते विसर्जयित्वा स्वजनं रथं पौरांस्तथा जनान् धारयन् मनसा दुःखम् इन्द्रियाणि निगृह्य च प्रविवेश आत्मवान् वेश्म मातुः अप्रियशंसिवान् सर्वे अपि अभिजनः श्रीमान् श्रीमतः सत्यवादिनः न अलक्षयत रामस्य कञ्चित् आकारम् आनने उचितं च महाबाहुः न जहौ हर्षमात्मवान् शारदः समुदीर्ण अंशुचन्द्रः तेजः इव आत्मजम् वाचा मधुरया रामः सर्वं सम्मानयन् जनं मातुः समीपं धर्मात्मा प्रविवेश महायशाः तं गुणैः समतां प्राप्तः भ्राता विपुलविक्रमः सौमित्रिः अनुवव्राज धारयन् दुःखमात्मजं प्रविश्य वेश्म अतिभृशं मुदायुधं समीक्ष्यतां च अर्थविपत्तिम् आगताम् न चैव रामो अत्र जगाम विक्रियां सुहृज्जनस्य आत्मविपत्तिशङ्कया इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 19 सर्गः सीतारामाभ्यां नमः 20 सर्गः तस्मिन् सुपुरुषव्याघ्रे निष्क्रामति कृत अञ्जलौ अर्थशब्दः महान् यज्ञे स्त्रीणाम् अन्तःपुरे तदा कृत्येषु अचोदितः पित्रा सर्वस्य अन्तःपुरस्य च गतिश्च शरणं च आसीत् स रामो अद्य प्रवत्स्यति कौसल्यायां यथा युक्तः जनन्यां वर्तते सदा तथैव वर्तते अस्मासु जन्म प्रभृतिराघवः न क्रुध्यति अभिशप्तो अपि क्रोधनीयानि वर्जयन् क्रुद्धान् प्रसादयन् सर्वान् स इतः अद्य प्रवत्स्यति
बुद्धिः बत नः राजा जीवलोकं चरति अयं यो गतिं सर्वभूतानां परित्यजति राघवम् इति सर्वाः महिष्याः ताः विवत्सा इव धेनवः पतिम् आचुक्रुषुश्चापि सस्वनं चापि चुक्रुषुः सखी च अन्तःपुरे घोरमार्तशब्दं महीपतिः पुत्रशोक अभितसन्तप्तः श्रुत्वा विअलीयत आसने रामस्तु वृषमायस्तः निःश्वसन् इव कुञ्जरः जगामसहितः भ्रात्रा मातुः अन्तःपुरं वशी सः अपश्यत् पुरुषं तत्र वृद्धं परमपूजितम् उपविष्टं गृहद्वारि तिष्ठतश्च अपरान् बहून् दृष्ट्वा एव तु तदा रामं ते सर्वे समुपस्थिताः जयेन जयतां श्रेष्ठं वर्धयन्ति स्म राघवं प्रविश्य प्रथमां कक्ष्यां द्वितीयायां ददर्श सः ब्राह्मणान् वेदसम्पन्नान् वृद्धान् राज्ञा अभिसत्कृतान् प्रणम्य रामः तान् वृद्धान् तृतीयायां ददर्श सः स्त्रियः बालाश्च वृद्धाश्च द्वाररक्षणतत्पराः वर्धयित्वा प्रकृष्टाः ताः प्रविश्य च गृहं स्त्रियः न्यवेदयन्त त्वरितं राममातुः प्रियं तदा कौसल्यापि तदा देवी रात्रिं स्थित्वा समाहिता प्रभाते च अकरोत् पूजां विष्णोः पुत्रहितैषिणी सा क्षौमवसना हृष्टा नित्यं व्रतपरायणा अग्निं जुहोति स्म तदा मन्त्रवत् कृतं मङ्गला प्रविश्य तो तदा रामः मातुरन्तःपुरं शुभं ददर्श मातरं तत्र हावयन्तीं हुताशनं देवकार्यनिमित्तं च तत्र अपश्यत् समुद्यतं दधि अच्छतघृतं चैव मोदकान् हविषः तथा लाजान्माल्यानि शुक्लानि पायसं कृसरं तदा समिदः पूर्णकुम्भांश ददर्श रघुनन्दनः तां शुक्लक्षौमसंवीतां व्रतयोगेन कर्षितां तर्पयन्तीं ददर्श अद्भिः देवतां वरवर्णिनीं सा चिरस्य आत्मजं दृष्ट्वा मातृनन्दनमागतम् अभिचक्राम संहृष्टा किशोरं बडवायथा स मातरम् उपक्रान्ताम् उपसङ्गृह्य राघवः परिष्वक्तंश्च बाहुभ्याम् अवग्रातश्च मूर्धनि तमुवाच दुरादर्शं राघवं सुतमात्मनः कौसल्या पुत्रवात्सल्यात् इदं प्रियहितं वचः वृद्धानां धर्मशीलानां राजर्षीणां महात्मना प्राप्नुहि आयुश्च कीर्तिं च धर्मं चापि उचितं कुले सत्यप्रतिज्ञं पितरं राजानं पश्य राघव अद्य एव त्वां च धर्मात्मा यव्वराज्ये अभिषिच्यति दत्तम् आसनमालभ्य भोजनेन निमन्त्रितः मातरं राघव किञ्चित् प्रसार्य अञ्जलिम् अब्रवीत् स स्वभावविनीतश्च गौरवाच्च तथा नतः प्रस्थितः दण्डकारण्यम् आप्रष्टुम् उपचक्रमे देवी नूनं च जानीषे महद्भयम् उपस्थितम् इदं तव च दुःखाय वैदेह्या लक्ष्मणस्य च गमिष्ये दण्डकारण्यं किम् अनेन आसनेन मे विष्ठरासनयोग्यः हि कालो अयं माम् उपस्थितः चतुर्दश हि वर्षाणि वत्स्यामि विजने वने कन्दमूलफलैः जीवन् हित्वा मुनिवत् आमिषं भरताय महाराजः यव्वराज्यं प्रयच्छति मां पुनः दण्डकारण्यं विवासयति तापसं स षट् अष्टौ च वर्षाणि वत्स्यामि विजने वने आसेवमानः वन्यानि फलमूलैश्च वर्तयन् सा निष्कृता इव सालस्य यष्टिः परशुना वने पपात सहसा देवी देवता इव दिवश्च्युता ताम् अदुःखौचितां दृष्ट्वा पतितां खदलीमिव रामः तु उत्थापयामास मातरं गतचेतसम् उपावृत्या उत्थितां दीनं वडवामिव वाहितां पांसु गुण्ठित सर्वाङ्गीं विममर्श च पाणिना सा राघवम् उपासीनम् अदुःखार्था सुकोचिता उवाच परुषव्याघ्रम् उपशृण्वति लक्ष्मणे यदि पुत्र न जायेता मम शोकाय राघव न स्म दुःखम् अतः भूयः पश्येयम् अहम् अप्रजाः एक एव हि वन्द्यायाः शोकः भवति मानसः अप्रजा अस्मि इति सन्तापः न हि अन्यः पुत्र विद्यते न दृष्टपूर्वं कल्याणं सुखं वा पतिपौरुषे अपि पुत्रे विपश्येयम् इति राम आस्थितं मया सा बहूनि अमनोज्ञानि वाक्यानि हृदयच्छिदाम् अहं श्रोष्ये सपत्नीनाम्
अवराणां परासति अथो दुःखतरं किं नु प्रमदानां भविष्यति मम शोको विलापश्च यादृशः अयम् अनन्तकः त्वयि सन्निहिते अपि एवम् अहम् आसं निराकृता किं पुनः प्रउषिते तात ध्रुवं मरणमेव हि अत्यन्तं निगृहीता अस्मि भर्तुः नित्यम् असम्मता परिवारेण कैकेय्याः समावापि अथवा अवरा यो हि मां सेवते कश्चिद् अपि वापि अनुवर्तते कैकेय्याः पुत्रमन्वीक्ष्य स जनः न अभिभाषते नित्यक्रोधतया तस्याः कथं नो करवादि तत् कैकेय्या वदनं द्रष्टुं पुत्र शक्ष्यामि दुर्गता 10-7 च वर्षाणि जातस्य तव राघव अतीतानि प्रकाङ्क्षन्त्या मया दुःखपरिचयं तद् अक्षयं महद्दुःखं न उत्सहे सहितुं चिरात् विप्रकारं सपत्नीनाम् एवं जीर्णापि राघव अपश्यन्ति तव मुखं परिपूर्णशशिप्रभं कृपणा वर्तयिष्यामि कथं कृपणजीविका उपवासैश्च योगैश्च बहुभिश्च परिश्रमैः दुःखसंवर्धितः मोगं त्वं हि दुर्गतया मया स्थिरं नो हृदयं मन्ये मम इदं यन्न धीर्यते प्रावृषीव महानद्याः स्पृष्टं कूलं नव अम्बसा ममैव नूनं मरणं न विद्यते न च अवकाशः अस्ति यमच्चये मम यद् अन्तकः अद्य एव न मां जिगीषति प्रसह्य सिंहः रुदति मृगीम् इव स्थिरं हि नूनं हृदयं मम आयसं न विद्यते यद् भुवि न विदीर्यते अनेन दुःखेन च देहम् अर्पितं ध्रुवं हि अकाले मरणं न विद्यते इदं तु दुःखं यद् अनर्थकानि मे व्रतानि दानानि च संयमाश्च हि तपश्च तप्तं यद् अपत्यकाम्यया सुनिष्फलं बीजम् इव उक्तम् ऊषरे यदि हि अकाले मरणं यदृच्छया लभेत कश्चित् गुरुदुःखकर्षितः गता अहम् अद्य एव परेत संसदं विना त्वया धेनुः इव आत्मजेन वै अथापि किं जीवितम् अद्य मे वृथा त्वया विना चन्द्रनिव आननप्रभ अनुव्रजिष्यामि वनं त्वया एव गौः सुदुर्बला वत्सम् इव अभिकाङ्क्षया वृषम् असुखम् अमर्षिता तदा बहुविललाप समीच्यत राघवं व्यसनम् उपनिशाम्य सा महत् सुतम् इव बद्धम् अवेक्ष्य किन्नरी इत्याशि श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 20 सर्गः सीतारामाभ्यां नमः।